चन्द्रमा मनसो जास्तश्चक्षुः सूर्यो अजायत श्रोत्राद् वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदान्तरिक्षगो शेषणाद्योः समवर्तत पदव्यां भूमिर्देशः श्रोत्रात् तथा लोकान् अकल्पयन् यत्पुरुषेण हविषा देवाजज्ञमतन्वत वसन्तोऽस्यासीद्राज्य ग्रीकम इदमः सारद्धवे सप्तास्यासन् परिदयस्त्रे सप्तासामेधाः करेताः देवाचतियन्तन्नवाना आवदनन् पुरुखां पशुं यज्ञेन यज्ञमयजान्तदेवास्तानि धर्माणि प्रथमान्य सन्नादेहनाकं महिमानः सजं पूर्वे साध्याः सन्ति देवाः अरे पर कैमरा बंद हो बैठे नहीं है तो है भेट कैमरा बंद हो गया